आनन्दरूप भगवन्नयितेऽवतारे प्राप्ते प्रदीप्तभवदङ्गनिरीयमाणैः कान्तिव्रजैरिव घनाघनमण्डलैर्याम् आवृण्वती विरुरुचे किल वर्षवेला आशासु शीतलतरासु पयोधतोयैः आशासिताप्तिविवशेषु ससज्जनेषु नैषाकरोधयविधौ निशि मध्यमायाम् क्लेशापहस्त्रिजगताम् त्वमिहाविरासीः बाल्यसृशापि वपुषा ददुषा विभूति उद्युत्किरीटकटकाङ्गदहारभासा शङ्कारि वारि जगदा परिभासितेन मेघासितेन परिलेसितसूतिगेः वक्षस्थली सुखनिलीन विलासि लक्ष्मीम् मन्दाक्षलक्षितकटाक्ष विमोक्षभेदैः तन्मन्दिरस्य कलहंस कृतामलक्ष्मीम् मुन्मार्जयन्निव विराजित वासुदेव शौरिस्तु धीरमुनिमण्डलचेतसोऽपि दूरस्थितं वपुरुदीक्ष निजेक्षणाभ्याम् आनन्दबाष्पपुलकोद्गमगद्गदार्द्रा तुष्टावदृष्टिमकरन्दरसम्भवन्तम् देव प्रसीद परपूरुषतापवल्ली निर्लूनिधात्र समनेत्र कलाविलासिन् खेदानपाकुरु कृपा गुरुभिः कटाक्षैः इत्यादि तेन मुदितेन चिरं नुतो भूः मात्रा च नेत्र सलिलाश्रुतगात्रवल्या स्तोत्रैरभिष्टुतगुणः करुणालयस्त्वम् प्राचीनजन्मयुगलम् प्रतिबोध्यताभ्याम् मातुर्गिरा दधितमानुषबालवेषम् त्वत्प्रेरितस्तदनु नन्दतनूजयाते व्यत्यासमारचयितुम् स हि शूरसूनुः त्वां हस्तयोरद्रुतचित्तविधार्यमायैः अम्भोरुहस्तकलहंस किशोररम्यम् जाता तदा पशुपसद्मनियोगनिद्रा निद्रा विमुद्रितमथा कृतपौरलोकम् त्वत्प्रेरणात् किमिह चित्रमुचेतनैर्यत् द्वारैः स्वयं व्यगटि सङ्घटितैः सुखाढम् शेषेण भूरि पणवारितवारिणाथ स्वैरं प्रदर्शितपथो मणिदीपितेन त्वां धारयन् स खलु धन्यतमः प्रत्यस्ते सोऽयं त्वमीश मम नाशय रोगवेगान् सोऽयं त्वमीश मम नाशय रोगवेगान् आनन्दरूप भगवन्नयितेऽवतारे